योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः यतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः शास्त्रप्रणयिनः विद्याव्यासङ्गिनः संस्कृतभाषानुरागिणः भवन्तः सर्वेपि सज्जनाः स्वजनाः। भवन्तः सर्वेपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन अद्य पुनरेकवारं फाल्गुनमासे कृष्णपक्षे चतुर्दश्यां भृगुवासरे एतदनुसारं मार्चमासस्य 28तमे दिनाङ्के 25 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा समेषां स्वागतं च कृत्वा पुनरेकवारं वयं मङ्गलाचरणपूर्वकं सद्ग्रन्थं सेवयामः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। विवेकचूडामणिः भगवत्पादानां श्रीमच्छङ्कराचार्याणाम् एकः दार्शनिकः ग्रन्थः अस्ति। अयं प्रकरणग्रन्थः वर्तते। एतस्मिन् ग्रन्थे ध्यानसाधना इति प्रकरणं चलति। किं नाम ध्यानम् एवं च का साधना। तर्हि ध्यानं कस्य कर्तव्यम्? अत्र भगवत्पादाः कथयन्ति यत् ब्रह्मतत्त्वस्य ध्यानं कर्तव्यं। यद् ब्रह्मतत्त्वं तत्त्वमसीति महावाक्ये निरूपितं वर्तते। तर्हि अत्र विशिष्टः अर्थः यस्य श्लोकस्य अस्माभिः ज्ञेयः अस्ति सः श्लोकः अस्ति भ्रान्तिकल्पितजगत्कलाश्रयं स्वाश्रयं च सदसद्विलक्षणं निष्कलं निरुपमानवद्धियत्
ब्रह्मतत्त्वमसि भावयात्मनि। अत्र रथोद्धता छन्दः, ध्रुवपङ्क्तिः समाना। तव आत्मनि ब्रह्मतत्त्वमस्ति तद्भावय। अत्र भगवत्पादाः कथयन्ति दृश्यमानं जगत् यस्य जगतः एकं नाम अस्ति प्रपञ्चः। प्रपञ्च शब्दस्य अर्थः भवति पञ्चमहाभूतेभ्यः निर्मितं यत् जगत् तस्यापि एका संज्ञा भवति। प्रपञ्चयुक्तम् इदं जगत्। एतस्मिन् जगति अस्माकम् आगमनं भवति। आगमनानन्तरम् एकमेव कार्यम् अस्माकं भवति, तत् कार्यमस्ति सर्वमपि अत्र प्रक्षिप्तं वर्तते। अर्थात् जगद्निर्माणं कृत्वा परमात्मना सर्वम् अत्र प्रक्षिप्तम्, अर्थात् शनैः शनैः सर्वं स्थापितम्। एवं च इदं जगत् एकम् अधिष्ठानम् अस्ति। अधिष्ठान शब्दस्य अर्थः भवति स्थानम्। भगवद्गीतायाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधं तद्वत्। यदा एकम् अधिष्ठानं स्थानं प्राप्यते, यस्मिन् कस्मिन्नपि स्थाने कश्चित् जीवः कश्चित् मनुष्यः वसति, तदनन्तरं कल्पनाजगतः प्रारम्भः भवति। अर्थात् मनुष्यः काल्पनिके जगति वसति, अधिकः कालः तस्य कल्पना जगति एव गच्छति। प्रत्येकं मनुष्यस्य अयं स्वभावः। एवं च प्रत्येकं मनुष्यस्य एकं पृथक् पृथक् काल्पनिकं जगत् भवति। भगवत्पादाः कथयन्ति सा भ्रान्तिः। भ्रान्तिः नाम या कल्पना क्रियते सा कल्पना एका भ्रान्तिः, एकः भ्रमः। भ्रम शब्दः अस्ति पुल्लिङ्गे, भ्रान्ति शब्दः अस्ति स्त्रीलिङ्गे। तर्हि इयम् अस्माकं भ्रान्तिः, अयम् अस्माकं भ्रमः। अर्थात् कल्पना जगति मनुष्यः एकस्मिन् स्थाने स्थित्वा विविधां कल्पनां करोति। तेन कारणेन किं? तर्हि तेन कारणेन यः एकः भ्रमः समुत्पद्यते, मनुष्यः विचारयति यद् मम कल्पनायाः जगत् एव वास्तविकं जगत् अस्ति। तेन कारणेन सः भ्रान्तः भवति इति कृत्वा एवमेव तस्य जीवनं तत्रैव व्यतीतं भवति। रज्जौ सर्पाभासः तद्वत् भ्रमः भवति। पश्चात् तत्र अध्यारोपः भवति। अध्यारोपः इत्यस्य अर्थः अस्ति आरोपणम्। यस्यां कल्पनायां सुखं नास्ति तस्यां कल्पनायां सुखम् अनुभवति इति अध्यारोपः। कदाचित् मनुष्यः विचारयति यद् वास्तविकं जगत् अस्ति तत्र तु सुखं नास्ति, तर्हि कल्पनायां यत् जगत् अस्ति तस्य जगतः काल्पनिकी या एका विचारसृष्टिः वर्तते, तया यदि सुखम् अनुभवामि चेत् तत्र का विप्रतिपत्तिः, का हानिः? यदि कश्चित् मनुष्यः कल्पना जगति सुखम् अनुभवति चेत् तत्र का बाधा? वास्तविके जगति सः दुःखी अस्ति, किन्तु कल्पना जगति सः सुखी अस्ति।
चेत् तेन सुखं न प्राप्तव्यं, सुखस्य अनुभवः न कर्तव्यः। भगवत्पादाः कथयन्ति तत् सुखं नास्ति, सुखात्मकः भ्रमः अस्ति। एवं च भ्रमे जीवनं न गच्छेत् सः मनुष्यः भ्रान्तः अस्ति, भ्रमितः अस्ति, रज्जौ सर्पाभासः वर्तते। तर्हि अत्र अध्यारोपः न कर्तव्यः। अध्यारोपः नाम सुखं नास्ति किन्तु सुखस्य आरोपणं, तथा न कर्तव्यम्। अतः अधिष्ठानं भवति चेत् अध्यारोपः भवति। यदि स्थानमस्ति पश्चात् कल्पनायाः प्रारम्भः भवति। यः कोऽपि जीवः कल्पनां करोति किन्तु कल्पनायाः पूर्वं स्थानम् अपेक्षितं वर्तते। कुत्र स्थित्वा कल्पना कर्तव्या? गृहे तिष्ठति, समुद्रतटे तिष्ठति, मन्दिरे तिष्ठति, विद्यालये तिष्ठति, कुत्रचित् तस्य उपस्थितिः भवति। उपविश्य कल्पनां करोति तर्हि सर्वादौ स्थानमपेक्षितं, स्थानानन्तरं पुनः अत्र कल्पनायाः प्रारम्भः भवति। अतः यत् इदं जगत् वर्तते एतस्य जगतः अधिष्ठानम् अर्थात् आधारः अपि ईश्वरः एव वर्तते। अस्माभिः किं विचार्यते? अस्माकं सर्वेषाम् आधारः इदं जगत् अस्ति, जगदाधारेण वयं स्थिताः। किन्तु भगवत्पादाः कथयन्ति जगदाधारेण स्थितिः नास्ति, अपितु ब्रह्मतत्त्वाधारेण अस्माकं स्थितिः वर्तते। यः निराधारः अस्ति तस्य निराधारस्यापि आधारः परमात्मा अस्ति, जगत् नास्ति। अतः जगतः आधारः न धर्तव्यः, ईश्वरस्य आधारः धर्तव्यः। अतः अत्र उक्तं यद् ब्रह्मतत्त्वं जगति अस्ति तदेव ब्रह्मतत्त्वं त्वयि अस्ति, अर्थात् अस्मासु वर्तते। एवं च जगत् परिवर्तनशीलम् अस्ति किन्तु ब्रह्मतत्त्वं परिवर्तनशीलं नास्ति। दिने दिने सा परिवर्तमाना वा दिने दिने तत् परिवर्तितं भवति, परिवर्तनं भवति, किन्तु तत् परिवर्तनं बाह्य जगति वर्तते। क्षणे क्षणे यन्नवतामुपैति तदेव रूपं रमणीयतायाः। तर्हि तत्रापि क्षणे क्षणे यन्नवतामुपैति। केचन जनाः विचारयन्ति यत् प्रतिदिनं प्रातःकाले सूर्यः समानः एव भवति। प्रतिदिनं सूर्यः समानः न भवति। प्रतिदिनं नित्यः नूतनः सूर्यः भवति। भवतु एकः एव सूर्यः अस्ति, किन्तु सः सूर्यः परिवर्तनशीलः वर्तते। प्रातः 7 यः सूर्यः भवति स एव सूर्यः 8 न भवति, परिवर्तनशीलः वर्तते। कथनस्य तात्पर्यं बाह्यजगति यत्किमपि अस्माभिः दृश्यते तत्सर्वं परिवर्तनशीलम् अस्ति, किन्तु जनाः वदन्ति यद् अयं संसारः परिवर्तनशीलः वर्तते। परिवर्तनं तु संसारस्य नियमः इति जनाः वदन्ति। तर्हि अत्र संसारः नाम जगत्। संसारशब्दस्य एकः अर्थः भवति जगत्। संसारशब्दस्य का व्याख्या? सततं संसरति इति संसारः। जगत् शब्दस्य कः अर्थः? जगत् शब्दस्य का व्याख्या? गच्छति इति जगत्। तत्र गत्यर्थक धातुः वर्तते। गच्छति इति जगत्। प्रतिक्षणं गच्छति अर्थात परिवर्तनं गच्छति।
नीतिशतके एकः श्लोकः वर्तते, परिवर्तिनि संसारे मृतः को वा न जायते, सजातो येन जातेन याति वंशसमुन्नति। तर्हि संसारः परिवर्तनशीलः अस्ति, तर्हि एतस्मिन् परिवर्तनशीले संसारे अपरिवर्तनशीलं किं? तर्हि ब्रह्मतत्त्वम्। यस्य ब्रह्मतत्त्वस्य प्रतिक्षणं परिवर्तनं न भवति तद् ब्रह्मतत्त्वं तु सदा सर्वदा समानम् एव भवति, समानमेव भवति। सत्युगे ब्रह्मतत्त्वस्य या कल्पना कृता वा, या व्याख्या कृता वा, यत् स्वरूपं दर्शितं तादृशमेव स्वरूपं ब्रह्मतत्त्वस्य कलिकाले वर्तमानकालेऽपि वर्तते। समयः परिवर्तनशीलः अस्ति, कालः परिवर्तनशीलः अस्ति इति कृत्वा अस्माभिः कदाचित् अयं युगः सत्युगः अस्ति, अयं युगः त्रेतायुगः अस्ति इति उच्यते, किन्तु सर्वेषु युगेषु ब्रह्मतत्त्वं समानमस्ति। तादृशस्य ब्रह्मतत्त्वस्य त्वया अहर्निशं चिन्तनं कर्तव्यमस्ति इति भगवत्पादाः कथयन्ति। युगशब्द पुल्लिङ्गेऽप्यस्ति, युगशब्द नपुंसकलिङ्गे अपि अस्ति। युगः युगौ युगाः, युगं युगे युगानि। रामवद् अपि रूपाणि भवन्ति, ज्ञानवत् अपि रूपाणि भवन्ति। तर्हि अत्र ब्रह्मतत्त्वं समानं वर्तते। तत्र परिवर्तनशीलः स्वभावः नास्ति, ईश्वरस्य स्वभावः परिवर्तनशीलः नास्ति। मनुष्यस्य स्वभावः कदाचित् कदाचित् परिवर्तनशीलतां प्राप्नोति। यद् एतस्य स्वभावः इदानीं परिवर्तितः, हृदयसङ्क्रान्तिः सञ्जाता। यस्य परिवर्तनं भवति तत्र जगतः प्रभावः अस्ति इति अस्माभिः अवगन्तव्यम्। परिवर्तनं कस्य भवति? जगतः भवति। तर्हि अस्माभिः विचार्यते यदस्माकं जीवने परिवर्तनम् आगच्छति चेत् तत् परिवर्तनं नानेतव्यम् इति न, किन्तु यस्य केन्द्रस्थाने ब्रह्मतत्त्वम् अस्ति तद् व्यक्तित्वं समानमेव भवति, तत्र परिवर्तनं न भवति। यथा उदेति सविता रक्तः, रक्त एवास्तमेति च, संपत्तौ च विपत्तौ च महताम् एकरूपता, तत्र एकरूपता भवति। अत्र बाह्यपरिवर्तनम् अर्थात् जगत्, आभ्यन्तरिका स्थिरता अर्थात् ब्रह्मतत्त्वम्। तर्हि इदमेव कथनम् अस्माकं गुर्जर भाषायां या एका भजन परंपरा वर्तते, तत्र एका महिला संजाता पानबाई, तेन यदेकं भजनं निर्मितं, मेरु रे डगे पण जेना मन नो डगे रे पानबाई। तर्हि अत्र मेरु तो डगे अर्थात जगत परिवर्तनशीलमस्ति, तत् परिवर्तनं भविष्यति, किन्तु मन नो डगे, अत्र मन नो डगे अर्थात तद् ब्रह्मतत्त्वमस्ति, तत् स्थिरं भवति, अनवरतं तिष्ठति, तत्र परिवर्तनं नास्ति। दार्शनिकं चिन्तनं वर्तते तस्मिन् भजने, अस्माभिः सावधानेन श्रूयते चेत् ज्ञातुं शक्यते, नान्यथा न। तर्हि अत्रापि उक्तं यत् ब्रह्मतत्त्वं समानम् अस्ति। यथा भगवता श्रीरामचन्द्रस्य एकः प्रसिद्धः श्लोकः वर्तते प्रतिमा नाटके, आहुतस्याभिषेकाय विसृष्टस्य वनाय च न मया लक्षितस्तस्य स्वल्पोऽप्याकार विभ्रमः। एकः द्वारपालः आगच्छति, भगवन्तं रामचन्द्रम् उद्दिश्य कथयति यत् भवतां राज्याभिषेकः वर्तते, अभिषेकः अस्ति, आगम्यताम्। आह्वयन्ति तत्र। पुनः क्षणानन्तरं द्वितीयः सन्देशः आगच्छति,
यदिदानीं राज्याभिषेकः नास्ति, इदानीं 14 वर्षात्मकः वनवासः अस्ति, भवता वनं गन्तव्यमस्ति, तर्हि तत्र भगवता श्रीरामचन्द्रस्य स्थितिपरिवर्तनं नास्ति। अत्र स्थितिपरिवर्तनं नास्ति अर्थात् राज्याभिषेकः अर्थात् सुखात्मकः कालः, वनगमनम् अर्थात् दुःखात्मकः कालः। अत्रापि यस्य मनसि, यस्य प्रकृतौ, यस्य कल्पनायां परिवर्तनं नागच्छति, ब्रह्मतत्त्वम्। ब्रह्मतत्त्वे परिवर्तनं नास्ति। अत्र इदम् एकं स्थानं तादृशं वर्तते भगवतः श्रीरामचन्द्रस्य। इदं स्थानं नाम यदा अभिषेकस्य वार्ता आगच्छति पुनः तत्रैव वनगमनस्य वार्ता आगच्छति, किन्तु तत्र भगवतः श्रीरामचन्द्रस्य स्थितिः समाना वर्तते। इदमेकं स्थानं तादृशमस्ति यस्मिन् स्थाने भगवान् श्रीरामः मनुष्यरूपेण नागतः अपितु साक्षात् परब्रह्म अस्ति इत्येव वक्तुं शक्यते। अन्यथा पुनः वनं गत्वा सीतावियोगे सह रामः क्रन्दति, भवतु लीला अस्ति, मानवरूपेण लीला अस्ति, किन्तु तथापि तत्र परिवर्तनं दर्शितं भगवतः श्रीरामचन्द्रस्य। किन्तु अत्र आहूतस्याभिषेकाय विसृष्टस्य वनाय च इमामेव चर्चां करोति तुलसीदासः रामचरितमानसे। प्रसन्नतां यान गताभिषेकतः तथा न ममले वनवास दुःखतः मुखाम्बुज श्री रघुनन्दनस्य मे सदास्तु सा मंजुल मंगलप्रदा। बहु महत्वपूर्णः अयं श्लोकः वर्तते। तर्हि यद् अपरिवर्तनशीलम् अस्ति तत्तत्त्वं ब्रह्मतत्त्वम् अस्ति। किमर्थं तस्य चिन्तनं कर्तव्यं? तत्र परिवर्तनं नास्ति, समानमेव वर्तते, तद् ब्रह्मतत्त्वं समानम् अस्ति, नैरन्तर्येण तिष्ठति। इदं जगत् नैरन्तर्येण न तिष्ठति, एतस्यापि एका समयमर्यादा वर्तते। तावत्कालपर्यन्तम् इदं जगत् अस्ति। जगतः यद् अस्तित्वं वर्तते तावदेव अस्तित्वम् अस्माकं नास्ति। किन्तु यदा जगत् न भवति, यदा अस्माकं स्थितिः न भवति, तदानीमपि यस्य स्थितिः भवति सा स्थितिः नाम ब्रह्मतत्त्वम्। अतः तादृशस्य ब्रह्मतत्त्वस्य त्वया आत्मनि चिन्तनं कर्तव्यम्। अहं ब्रह्मास्मि इत्यस्य अनुभवः वा तत्त्वमसि इति महावाक्यस्य अनुभवः त्वया कर्तव्यम्। स्थूलपदार्थाः ये सन्ति ते इन्द्रियगम्याः भवन्ति। इन्द्रियगम्याः अर्थात् अस्माकं यानि इन्द्रियाणि सन्ति तैः इन्द्रियैः स्थूलपदार्थानां परिचयः भवति। यदा एकः पदार्थः अस्ति उष्णः वा शीतः केन ज्ञातुं शक्यते? तर्हि स्पर्शेन्द्रियेण तद् ज्ञातुं शक्यते। पुनः एकः पदार्थः अस्ति स्वादग्रहणं यदा क्रियते तदानीं ज्ञातुं शक्यते यदिदं तिक्तमस्ति वा कटु अस्ति इति। तर्हि इन्द्रियं कथयति यद् अत्र तु मधुरता अस्ति वा लवणम् अस्ति अधिकं। तर्हि इन्द्रियेण स्थूलपदार्थानां ज्ञानं भवति। तद्वत् सूक्ष्मपदार्थानां ज्ञानं बुद्ध्या मनसा च भवति। एकं स्थूलं जगत्, द्वितीयं सूक्ष्मं जगत्। स्थूलं जगत् यदस्ति तस्य अनुभवः भवति इन्द्रियैः, सूक्ष्मं जगत् अस्ति तस्य अनुभवः भवति बुद्ध्या मनसा च। किन्तु आत्मतत्त्वं तादृशं वर्तते यस्य आत्मतत्त्वस्य न तु स्थूलतारूपेण गणना भवति न तु सूक्ष्मतारूपेण गणना भवति। एतस्मात् कारणात् आत्मा इन्द्रियगम्यः अपि नास्ति, बुद्धिगम्यः अपि नास्ति इति कृत्वा सः इन्द्रियाणि पराण्याहुः, इन्द्रियेभ्यः परं मनः, मनसस्तु परा बुद्धिः, यो बुद्धेः परतस्तु सः। स्थिति दर्शिता भगवता श्रीकृष्णेन स्वयं उक्तम्, अहं परमात्मा अस्मि तथापि आत्मनः स्वरूपं प्रतिपादयामि। परमात्मा आत्मनः स्वरूपं निगदति। भगवद्गीतायाः इदमेकं वैशिष्ट्यं। भवन्तः जानन्ति भगवद्गीतायां कति विषयाः सन्ति?
आहत्य भगवद्गीतायाम् एकाधिक 800 विषयाः सन्ति। भगवद्गीतायाम् 801 विषय છે भगवद्गीताમાં। एकैकस्य विषयस्य यदि चर्चा क्रियते चेत् ज्ञातुं शक्यते भगवता श्रीकृष्णेन 700 तत्र 700 श्लोकाः सन्ति। भवतु सर्वेपि भगवता श्रीकृष्णेन उच्चारिताः न सन्ति, किन्तु 74 अधिकं 500 श्लोकाः भगवता श्रीकृष्णस्य मुखात् निस्सरिताः। तेषामेव श्लोकानां चिन्तनं कर्तव्यम्। आचार्यचरणाः श्रीमद्वल्लभाचार्याः कथयन्ति वेदाः श्रीकृष्णवाक्यानि ब्रह्मसूत्राणि चैव हि समाधिभाषाव्यासस्य प्रमाणं तच्चतुष्टयम्। अत्र श्रीकृष्णवाक्यानि इति उक्तम्, अर्थात् अर्जुन उवाच इति श्लोकाः न गणनीयाः, संजय उवाच इति श्लोकाः न गणनीयाः, धृतराष्ट्रस्य तु का कथा। तर्हि आत्मतत्त्वम् इन्द्रियगम्यं नास्ति, मनोगम्यं नास्ति, बुद्धिगम्यं नास्ति। अर्थात् आत्मनः परिचयः इन्द्रियैः न भविष्यति, आत्मनः परिचयः मनसा न भविष्यति, आत्मनः परिचयः बुद्ध्या न भविष्यति। तादृशमिदम् आत्मतत्त्वम्, अर्थात् आत्मतत्त्वं न स्थूलं न सूक्ष्मम्। स्थूलसूक्ष्मयोः अर्थः यदि ज्ञेयः अस्ति तर्हि स्थूलपदार्थानां बोधः भवति इन्द्रियैः, सूक्ष्मपदार्थानां बोधः भवति मनसा बुद्ध्या च। किन्तु आत्मा तु तदतिरिक्तः, तद्भिन्नः। अतः आत्मनः ज्ञानं न भविष्यति, बुद्ध्या न भविष्यति, एवं च मनसा न भविष्यति। यथा श्रीमद्भागवत महापुराणस्य यदि ज्ञानं प्राप्तव्यमस्ति चेदपि किम् उक्तं महापुरुषैः, भक्त्या भागवतं शास्त्रं न बुद्ध्या न च टीकया। यदि भागवतस्य ज्ञानं प्राप्तव्यमस्ति, परमतत्त्वस्य ज्ञानं प्राप्तव्यमस्ति, भातीदं सर्वलोकेषु गीयते नारदादिभिः वरिष्ठं सर्वशास्त्राणां तत्त्वं परमगोपितं। यत् परमं तत्त्वं तत्र गोपितमस्ति, तत्तत्त्वं यदि ज्ञेयमस्ति चेत् भक्त्या ज्ञातुं शक्यते। आत्मतत्त्वं ब्रह्मतत्त्वं हृदा ज्ञातुं शक्यते, न बुद्ध्या न मनसा न इन्द्रियैः। भक्त्या भागवतं शास्त्रं न बुद्ध्या न च टीकया। भवतु श्रीमद्भागवत महापुराणे बह्व्यः टीकाः सन्ति, किन्तु तासां सर्वासां टीकया भागवतस्य मूलं ज्ञानं भविष्यति, इयं कल्पना न कर्तव्या। एवं च अहं बुद्धिमान् अस्मि इति कृत्वा भागवतस्य विविधान् अर्थान् कर्तुं शक्नोमि, अयमपि एकः भ्रमः एव वर्तते। भागवतस्य ज्ञानं भवति भक्त्या। तद्वत् यत् चैतन्य तत्त्वमस्ति तत् चैतन्य तत्त्वं नाम आत्मतत्त्वम्। एवं च आत्मा किं करोति? इदानीम् एकं वचनं बहु सावधानेन श्रोतव्यम्। महत्वपूर्णः अयं विचारः। किं कथयति? तर्हि अत्र उक्तमस्ति बुद्ध्या आत्मनः ज्ञानं न भवति, मनसा आत्मनः ज्ञानं न भवति, इन्द्रियैः आत्मनः ज्ञानं न भवति, किन्तु यदा आत्मा भवति तदानीं मनः स्वकीयं कार्यं करोति, बुद्धिः स्वकीयं कार्यं करोति, इन्द्रियाणि स्वकीयं कार्यं कुर्वन्ति। अर्थात् आत्मनः प्रभावः तेषु वर्तते, तेषां प्रभावः आत्मनि नास्ति। इति कृत्वा अस्माकं शरीरे यावत् कालपर्यन्तम् आत्मा अस्ति तावत् कालपर्यन्तं सर्वेषामपि विषयाणां ज्ञानं भवति। आत्मनः का व्याख्या? आत्मनः व्याख्या का? तर्हि यच्चाप्नोति यदा दत्ते यच्चात्ति विषयानिह यच्चास्य सन्ततो भाव तस्मादात्मेति कीर्त्यते। अयं श्लोकः लिङ्गपुराणे अपि वर्तते, वायुपुराणे अपि अस्ति। आत्मनः व्याख्या तत्र प्रदत्ता, किन्तु एकेन सूत्रेण व्याख्या प्रदत्ता वर्तते आत्मनः। कश्चित् पृच्छति आत्मा अर्थात् किम्?
तर्हि तत्र लिखितं वर्तते ज्ञानाधिकरणम् आत्मा। ज्ञानस्य अधिकरणम् अस्ति आत्मा, अर्थात् ज्ञानस्य आधारः आत्मा अस्ति। आत्मा अस्ति चेत् ज्ञानम् अस्ति इति कृत्वा आत्मज्ञानं महत्त्वपूर्णम्। येन आत्मना ज्ञानं भवति तस्य एव आत्मनः ज्ञानं न प्राप्तव्यम्। तद् ज्ञानं महत्त्वपूर्णम् अस्ति। महत्त्वपूर्णमिदं वाक्यं पुनः कथयामि। येन आत्मना ज्ञानं प्राप्यते तस्य एव आत्मनः ज्ञानं न प्राप्तव्यम्। જે આત્મા દ્વારા જ્ઞાન થાય છે એ જ આત્માનું જ્ઞાન પ્રાપ્ત નહીં કરવાનું। अतः आत्मज्ञानं सर्वोत्कृष्टं महत्वपूर्णं वर्तते। भगवत्पादाः तस्मिन् विषये प्रेरयन्ति यद् आत्मज्ञानं महत्वपूर्णं। सर्वोत्कृष्टं ज्ञानं नाम आत्मज्ञानं। कोऽहम् इत्यस्य ज्ञानम् अत्र उक्तं वर्तते यत् स्थूलं जगत् भवतु वा सूक्ष्मं जगत् भवतु, द्वयोः अपि जगतोः परिचयः आत्मना भवति। आत्मा अस्ति चेत् ज्ञातुं शक्यते इदं स्थूलं जगत्, इदं सूक्ष्मं जगत्, इदं काल्पनिकं जगत्, इदं वास्तविकं जगत्। एतत् सर्वं ज्ञानं कुत्र तिष्ठति? आत्मनि तिष्ठति। मनः विचारयति न ज्ञानम् अहं कारयामि, बुद्धि विचारयति ज्ञानम् अहं कारयामि, इन्द्रियाणि कथयन्ति वयं ज्ञानं कारयामः। तथा नास्ति। ते ज्ञानं कारयन्ति किन्तु स्थूल जगतः सूक्ष्म जगतः आत्मज्ञानं तु ततोपरि वर्तते। तद् ज्ञानं प्राप्तव्यमस्ति। एवञ्च तद् कलारहितं वर्तते। कलारहितं किमर्थम् उक्तं? कलायां कुत्रचित् वृद्धिः भवति, कुत्रचित् क्षयः भवति। एकः शब्दः अस्ति कलाकरः। कलाकरः अर्थात् चन्द्रः। चन्द्रः कलां करोति। तद्वत् अत्र ब्रह्मतत्त्वं कीदृशमस्ति? तर्हि ब्रह्मतत्त्वम् एकमस्ति, ब्रह्मतत्त्वं व्याप्तमस्ति, ब्रह्मतत्त्वं समानमस्ति, ब्रह्मतत्त्वम् एकरसपूर्णं वर्तते। तत्र एक एव रसः, ब्रह्मानन्दसहोदरः, ब्रह्मरसः, आत्मरसः, बोधरसः इति उक्तम्। किमर्थं? तर्हि ब्रह्मतत्त्वम् अनुपमम् अस्ति, अतुलनीयम् अस्ति, अर्थात् उपमायाः आवश्यकता नास्ति। तर्हि अत्र पुनरेकवारं भगवत्पादैः उक्तं यद् एतस्य अनुपमस्य ब्रह्मणः चिन्तनं कर्तव्यम्। एतादृशं यद् ब्रह्मतत्त्वम् अस्ति तद् ब्रह्मतत्त्वम् अस्मासु निहितं वर्तते, आच्छादितम् अस्ति, गोपितम् अस्ति, आभ्यन्तरजगति एव अस्ति। बहिः परिभ्रमणं कृत्वा तद् अन्वेषणीयं नास्ति, त्वयि एव वर्तते। यथा मृगः सर्वत्र धावति किन्तु कुत्र कस्तूरी अस्ति नाभ्यामेव वर्तते किन्तु सः न जानाति। तद्वदस्माकं स्थितिः। वयं सर्वेपि मृगाः। अस्मासु ब्रह्मतत्त्वम् अस्ति किन्तु अस्माभिः बहिः परिभ्रमणं क्रियते। कदाचित् तत्र ब्रह्मतत्त्वं भवतु, सर्वत्र ब्रह्मतत्त्वं तु व्याप्तम् अस्ति। तर्हि व्याप्तमस्ति चेत् त्वयि अपि अस्ति। यथा श्रीमद्भागवत महापुराणे सप्तमस्कन्धे हिरण्यकशिपुः सर्वत्र गच्छति भगवतः अन्वेषणं कर्तुं। भगवान् विचारयति अयं सर्वत्र अन्वेषणं करिष्यति, स्वस्मिन् न आगमिष्यति इति कृत्वा परमात्मा तत्र गत्वा तिष्ठति। असुराः बहिर्मुखाः भवन्ति। भगवान् जानाति अयं बहिर्मुखः अस्ति, बहिः एव सर्वत्र अन्वेषणं करिष्यति, अन्तर्मुखी न भविष्यति। अतः परमात्मा तत्र गत्वा तिष्ठति। अस्माकमपि स्थितिः तादृशीरेव भवति। यदस्माभिः बहिः सर्वम् अन्वेषणं क्रियते किन्तु वास्तविकरूपेण तद् ब्रह्मतत्त्वं तु आभ्यन्तरजगति निहितं वर्तते, तस्य अनुभवः। अतः ब्रह्मतत्त्वस्य अनुभवं कर्तुं ब्रह्ममुहूर्तम् अस्ति। ब्रह्ममुहूर्तं नाम ब्रह्मतत्त्वस्य साक्षात् अनुभवः। अतः महापुरुषाः कथयन्ति येन जनेन ब्रह्ममुहूर्तं न विलोकितं सः जनः ब्रह्मतत्त्वं कदा द्रक्ष्यति? तर्हि ब्रह्मतत्त्वाय ब्रह्ममुहूर्तम्।
इतोपि अस्माकं व्याख्यानकालः बहु विलम्बेन वर्तते, नान्यथा अस्माकं व्याख्यानं तु चतुर्वादने भवतु। चतुर्वादने व्याख्यानं भवति चेत् ब्रह्ममुहूर्ते ब्रह्मतत्त्वस्य चर्चा भवति। इदानीं तु कालः व्यतीतः, किन्तु षड्वादने सपादषड्वादने अपि सर्वेपि महानुभावाः समुपस्थिताः न भवन्ति। केचन भवन्ति किन्तु सर्वे न भवन्ति। तर्हि चतुर्वादने तु केन प्रकारेण भविष्यन्ति? अत्र एकः वक्ता एकश्च श्रोता भविष्यति। तर्हि तथा नास्ति। एतस्य ब्रह्मतत्त्वस्य चिन्तनं त्वया अहर्निशं कर्तव्यमस्ति इति अत्र भगवत्पादानां तात्पर्यं वर्तते। तर्हि एवं प्रकारेण एतस्य तत्परतापूर्णस्य विषयस्य विचारः अस्माभिः नैरन्तर्येण कर्तव्यः वर्तते इति भगवत्पादाः कथयन्ति। नैरन्तर्येण, स तु दीर्घकालनैरन्तर्येण सत्कारासेवितो दृढभूमिः इति पातञ्जलयोगसूत्रे उक्तं वर्तते। अस्तु, कालचक्रं सूचयति यदिदानीं पूर्णं कर्तव्यं। धर्मस्य विजयो भूयाद् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।